हरे नमः। भवतां पुस्तके कः श्लोकः? द्वितीयोऽध्यायः। द्वितीयाध्यायः। ओके। शुको उवाच एवं पुरा धारणया आत्मयोनिः नष्टां स्मृतिं प्रत्यवरुह्य तुष्यन् तथा ससर्ज इदम् अमोघदृष्टिः यथाप्ययात् प्राग्व्यवसाय बुद्धिः। इदानीं वैराग्याख्य भगवतः विष्णोः स्थूलरूपस्य धारणाश्रयत्वं। धारणा नाम ध्यानात् पूर्वतन अवस्थितिः धारणा इत्युच्यते। धारणायाः आश्रयः कः? विष्णुः एव। अर्थात् विष्णुं स्वीकृत्य अस्माभिः यदि खण्डस्मृतिः क्रियते तदवयव एकैकस्य अवयवस्य ग्रहणेन तत्स्मरणं यदि क्रियते तर्हि धारणा भवति इति तस्य विष्णोः एव धारणाश्रयत्वम् एतावत्पर्यन्तम् उक्तम्। इदानीं किम् उच्यते? इदानीम् अस्मिन् अध्याये पुनः तत्तत् हृदय कमल कर्णिकान्तर्वर्तिनः हरेः स एव आत्मा इत्युच्यते। सर्वेषां मनसि यत् कमलं वर्तते तत् कमलस्य कर्णिका या वर्तते तदन्तर्वर्तिनः भगवतः हरेः आत्मा इति नामधेयम्। तादृश आत्मरूपस्य भगवतः विष्णोः धारणा विषयत्वम् एवं तदुपासकानां फलं किं भवति इति च अस्मिन् अध्याये उपदिशति शुकाचार्यः। तत्र प्रथमतः पुनः धारणायाम् अस्माकं क्षिप्रप्रवृत्तिः भवेत्, परन्तु धारणां प्रति को वा प्रवृत्तिं करोति किल? यः ज्ञानी वर्तते, योगी वर्तते, यदि तस्य इच्छा वर्तते तर्हि धारणायां सः प्रवृत्तो भवति। तस्य प्रवृत्त्यर्थं कश्चन उपायः अत्र इदानीम् उच्यते। एवञ्च धारणायां क्षिप्रप्रवृत्तये कुत्र कस्य दृष्टफला इयं धारणा। यतः अस्माभिः इदानीम् उच्यते, किम् उच्यते? सर्वैरपि धारणा करणीया। अर्थात् ब्रह्माण्डकोशस्य प्रतिमात्वं परिकल्प्य भगवद्रूपत्वं विज्ञाय तत्र पूर्ण ब्रह्माण्डकोशे भगवतः प्रतिमारूपत्वम् अर्थात् पादतलादारभ्य शिरः पर्यन्तं भगवदवयवाः सन्ति इति उक्तम्। एवञ्च तादृश एकैकस्य अवयवस्य कार्यं किम्? तस्मादवयवात् के समुत्पन्नाः? तेषां नियमनं कः करोति? तेषां देवानां कार्यं किम्? कस्य उपदेशं स्वीकृत्य अथवा कस्य आज्ञां शिरसि निधाय ते प्रवर्तयन्ति इत्यादिकं सर्वमपि धारणामध्ये अस्माभिः विचारणीयो भवति। अतः सा धारणा मुमुक्षुभिः धारणा करणीया इत्युक्तम्। परन्तु कस्य पुरुषस्य कुत्र अस्याः धारणायाः फलम् उपलब्धं वर्तते तत्प्रतिपादयतु। किमपि उदाहरणं मम आवश्यकम्। अनेन धारणा अत्यन्तं समीचीनतया विहिता।
तस्याः धारणायाः अनेन फलम् उपलब्धम् इत्यादिकं मां प्रतिवक्तव्यम्। एकम् उदाहरणं दीयताम्। धारणायाः समाश्रयणेन किमस्माकं फलम् उपलभ्यते? किञ्चित् दृष्टान्त कश्चन दृष्टान्तः किञ्चित् उदाहरणम् उपलभ्यते वा इति चेत् तादृशशङ्काम् उन्मूलयन् ब्रूहि यद्वा विपर्यये इति यः प्रश्नः पूर्वं प्रश्नः कृतः तस्य प्रश्नस्यापि इदानीं परिहारः क्रियते। एवं सुराधारणयात्मयोनिः नष्टां स्मृतिं प्रत्यवरुह्य तुष्यन् तथा ससर्ज इदम् अमोघदृष्टिः यथाप्ययात् प्राग् व्यवसाय बुद्धिः। धारणायाः फलं किं? केन पुरुषेण धारणा समाश्रिता? तत्फलं येन केनापि उपलब्धं वा इति प्रश्नस्य इदमेव उत्तरं। साक्षात् चतुर्मुख ब्रह्मा वर्तते किल, सः धारणां स्वीकृतवान्। तं प्रति साक्षात् भगवान् प्रत्यक्षतां गतः। अतः धारणायाः फलविषये अस्माकं साक्षात् चतुर्मुख ब्रह्मा एव उदाहरणं भवति इति अस्मिन् श्लोके इदानीम् उच्यते। तदेव उच्यते धारणया आत्मयोनिः। आत्मयोनिः कः? आत्मा नाम परमात्मा। आत्मा नाम परमात्मा, योनिः नाम कारणम्। आत्मा योनिः कारणं यस्य सः आत्मयोनिः चतुर्मुख ब्रह्मा। अर्थात् भगवान् किम् अकरोत्? किं कृतवान् भगवान्? किम् अकार्षीत् भगवान्? नाभिमध्ये कमलं सः ससर्ज। तस्मिन् कमले एव अयं चतुर्मुख ब्रह्मा समुत्पन्नः आविर्भूतः। अतः स्वकीयपुत्रं प्रत्येव सर्वम् उपदिदेश भगवान् नारायणः। सः धारणां विदाय भगवतः साक्षात्कारं लेभे इति अत्र उच्यते। अतः उच्यते परमात्मा, आत्मा नाम परमात्मा। परमात्मा किल चतुर्मुख ब्रह्मणः कारणं भवति, तस्मादेव समुत्पन्नः सः। अतः आत्मा योनिः कारणं यस्य सः आत्मयोनिः चतुर्मुख ब्रह्मा। सः पुरा तदेव उच्यते। एवं पुरा धारणया आत्मयोनिः नष्टां स्मृतिं प्रत्यवरुह्य तुष्टन्। पुरा प्राक्तनकाले सः अर्थात् सृष्टेः पूर्वम् इव सः आदिसृष्टौ कालेन नष्टां तिरोहितां प्राक्कल्पविषयां स्मृतिं, प्राक्कल्पविषया स्मृतिरपि तन्मनसि स्वरूपभूतमनसि आसीत् यद्यपि इदानीं तस्य जागरणम् आवश्यकं भवति। अतः तदुच्यते नष्टां नाम पूर्णरूपेण स्मृतिः यदि नष्टा भवति कथं वा इदानीं स्मरणम् उत्पद्यते? स्मृतिः कथम् उत्पद्यते? यदि संस्कारस्य नाशे। परन्तु संस्कारः नैव नष्टः, परन्तु तिरोहिता तिरोहिता तिरोहितः सः संस्कारः। अतः भगवदनुग्रहेण सः संस्कारः उद्भूतः। एवञ्च तिरोहितां प्राक्कल्पविषयां, प्राचीनकल्पे किम् अकरोत् चतुर्मुख ब्रह्मा? तत्सर्वम् इदानीं ज्ञातवान्। स्मृतिम् एवम् उक्तधारणया प्रत्यवरुह्य, या धारणा अस्माभिरुक्तं तां धारणां स्वीकृत्य साक्षात् चतुर्मुख ब्रह्मः प्रत्यवरुह्य अंकुरीकृत्य, अर्थात् तादृशधारणाम् अंकुरीकृत्य पुनः उज्जीवयन्, पुनः प्रतिलभ्य तुष्यन् तुष्यन् सन्तुष्टः सन् अलं बुद्धिं गच्छन् व्यवसाये जगत् सर्जन उद्योगे मया जगत् सर्जनीयं सृजनीयम् इति सः
जगत्सर्जन उद्योगे बुद्धिः तस्य वर्तते। अतः अत्र उक्तं किमुक्तं ससर्ज इदम् अमोघदृष्टिः यथाप्ययात् प्राग् व्यवसाय बुद्धिः। व्यवसाय बुद्धिः व्यवसाये बुद्धिः यस्य सः व्यवसाय बुद्धिः। व्यवसाये कस्मिन् व्यवसाये? व्यवसायो नाम प्रयत्नः। कस्मिन् प्रयत्ने? जगत्सर्जन प्रयत्ने इत्यर्थः। एवञ्च जगत्सर्जन प्रयत्ने अर्थात् सृष्टि प्रक्रियायां सः स्वकीयां बुद्धिं नियोजयामास। अतः प्राग्व्यवसाय बुद्धिः इति उक्तं तं प्रति। अनन्तरं किं कृतवान् सः? तत एव धारणया एव सः एवं अमोघदृष्टिः संजातः ब्रह्मा। अमोघदृष्टिः अप्ययात् प्राक् इत्यस्य अर्थः कः? प्रलयात् पूर्वं यथा संस्थितम् इदं जगत् दाता यथा पूर्वमसर्जयत् इति प्रसिद्धम् इदं वाक्यं। दता यथा पूर्वम् असृजत्। यथा पूर्वं पूर्वस्मिन् कल्पने यथा जगदासीत् तद्वदेव धारणया एतत् सर्वं विज्ञाय सः जगत् ससर्ज। इदं जगत् ससर्ज। एवं पुरा धारणयात्मयोनिः नष्टां स्मृतिं प्रत्यवरुह्य तुष्यन् तथा ससर्ज इदं जगत् ससर्ज। कः? अमोघदृष्टिः। कदा? यथा अप्ययात् प्राग् यथा आसीत् तथैव। कः? व्यवसाय बुद्धिः। एवञ्च कीदृशः व्यवसाय बुद्धिः? आत्मयोनिः सः पुरा धारणया स्मृतिं प्रत्यवरुह्य अत्यन्तं तुष्यन् अमोघदृष्टिः सन् अप्ययात् प्राक् यथा इदं जगतासीत् तद्वदेव इदानीं तथा ससर्ज। पुनः सृष्टिं चकार कारयामास। कः? एवञ्च धारणा केन समाश्रिता? चतुर्मुखब्रह्मणा धारणा समाश्रिता। धारणायाः फलं किम्? तस्य उत्तरं धारणायाः फलं किम्? विशेषरूपेण स्मृतिः गत प्राक्कालीन प्रलयात् पूर्वं यथा जगदासीत् तादृश जगद्विषयिका अत्यन्तं समीचीना स्मृतिः तस्य उपलब्धा। कुतः? किं कारणं? धारणया प्रत्यवरुह्य इति उक्तम्। एवञ्च धारणायाः फलं धारणा केन समाश्रिता इति उभयस्यापि प्रश्नस्य अत्र उत्तरं दत्तम्। एवं पुरा धारणयात्मयोनिः नष्टां स्मृतिं प्रत्यवरुह्य तुष्यन् तथा ससर्ज इदम् अमोघदृष्टिः यथाप्ययात् प्राक् व्यवसाय बुद्धिः। शब्दस्य हि ब्रह्मणेरपन्थाः यन्नामभिः ध्यायति धीरपार्थैः परिभ्रमन् तत्र न विन्दतेऽर्थान् मायामये वासनया शयानः। इदानीम् उच्यते वाङ्मनस गोचरस्य भगवतः कथं धारणा आलम्बनत्वं वाङ्मनस अगोचरस्य यतो वाचो निवर्तन्ते अप्राप्य मनसा सह अशब्दमस्पर्शमरूपमव्ययं तथा रसं नित्यमगन्धवच्चयत् अवचनेनैव प्रोवाच यद्वाचा नभ्युदितं येन वागभ्युद्यते यच्छ्रोत्रेण न शृणोति येन श्रोत्रमिदं श्रुतम् इत्यादि श्रुतयः मध्वाचार्यैः आरम्भे एव भाष्ये एव उदाहृताः सन्ति। अवचनेनैव प्रोवाच इति वर्तते। अतः एवञ्च
वागगोचरत्वं भगवतः उक्तम् यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति वर्तते। मनसः अगोचरत्वम् उच्यते, वागगोचरत्वम् उच्यते, शब्द अगोचरत्वम् उच्यते। एवं चेत् मनसा भगवतः धारणा कर्तुं कथं शक्यते भोः? धारणा नाम खण्डस्मृतिः। स्मृतेः विषयः कः भवति? विष्णुः। कथं विष्णुः भवति? यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति उक्तं किल। एवञ्च धारणायाः विषयत्वं विष्णोः कथं सङ्गच्छते इति यदि प्रश्नः क्रियते तर्हि इदमुत्तरं शब्दस्य हि ब्रह्मण एष पन्थाः इति अत्र इदानीम् उच्यते। हरे नमः। त्रिविक्रमः श्वः सर्वं वदामि। हरे नमः। श्रीकृष्णार्पणमस्तु। यद्यपि किञ्चिदिव श्रान्तः अद्य आरोग्यं नास्ति समीचीनम्। अस्तु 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 तथैव भवतु। एकादशी मध्ये यत्किञ्चित् यदि क्रियते तेन यत् पुण्यम् उपलभ्यते तेन पापस्य सर्वस्यापि पापविषमः भवति इति दृष्ट्या किञ्चिदिव समाचरितम्। हरे नमः। Что случилось, пока я отходила? Всегда вначале говорит, что не очень себя хорошо чувствует. О, Да, говорит, что чуть-чуть даже сделали хорошего пуньям. Говорит, это уже на избавление от грехов многих. Да, говорю, шлоки такие тут, конечно, без контекста. Я вот сейчас читаю, ну, так не сильно понятно. Если взять просто с нуля откуда-то ее. Ну да. Ну хорошо, ладненько тогда. Продолжим. спасибо. Все, да, Харе Кришна.